सर्वेभ्य नमो नमः। अद्य विशेष कार्यक्रमस्य अन्तर्गते अहम् अन्तराष्ट्रिय मातृभाषा दिवसस्य उपरि किञ्चित् वक्तुम् इच्छामि। मानवजीवने भाषायाः महती भूमिका अस्ति। भाषायाः माध्यमेन एक व्यक्ति अन्येन व्यक्तिना सह विचारविनिमयं करोति। विश्वे अनेकेषु देशेषु राज्येषु नगरेषु प्रदेशेषु च भिन्नाः भाषाः भाष्यन्ते। केषुचित् स्थानेषु धार्मिक भाषाशैली भिन्ना भवति, केषुचित् स्थानेषु सम्भाषणस्थ स्वरः भिन्नः भवति, परन्तु एतदपि जनानां सह संवादं कर्तुं प्रत्येक भाषा एव महत्त्वपूर्णं माध्यमम् अस्ति। भाषा एव सर्वान् बन्धयति सूत्रम्। एतस्य बन्धनस्य सुदृढीकरणाय प्रतिवर्ष एकविंशतिः दिनाङ्के फरवरी मासस्य अन्तराष्ट्रिय मातृभाषा दिवसः आचर्यते। अस्माकं च मातृभाषा ओडिया अस्ति। ओडिया भारतस्य उड़ीसा राज्ये भाष्यते। इयं भाषा अत्र राज्यसर्वकारस्य राजभाषा अपि अस्ति। अन्ते अहं वक्तुम् इच्छामि मम मातृभाषा ओडिया इति विषये अहं गर्वितः अस्मि। धन्यवादः। मङ्गलं भवतु ते वसा।